सर्वेभ्यः नमो नमः। अद्य अहं डॉक्टर अनिल कुमार शर्मा, प्राध्यापकः, राजकीय वरिष्ठ उपाध्याय, संस्कृतविद्यालयः विराटनगरम्। प्रियछात्राः, अद्य वयं भर्तृहरिणा विरचितं यत् नीतिशतकम् अस्ति तस्य अग्रिमं पाठं पठामः। अत्र 54 श्लोकतः प्रारम्भं कुर्मः। बहु गेयं छन्दः महोदय बालकाः। अत्र जाड्यं ह्रीमति गण्यते व्रतरुचौ दम्भः शुचौ कैतवम् शूरे निर्घृणिता मुनौ विमतिता दैन्यं प्रिया लापिनी तेजस्विन्यवलिप्तता मुखरिता वक्तर्यशक्ति स्थिरम् तत्को नाम गुणो भवेत् स गुणिनां यो दुर्जनैर्नाङ्कितः। एकवारं पुनः गायामः। जाड्यं ह्रीमति गण्यते व्रतरुचौ दम्भः शुचौ कैतवम् शूरे निर्घृणता मुनौ विमतिता दैन्यं प्रिया लापिनी तेजस्विन्यवलिप्तता मुखरिता वक्तर्यशक्ति स्थिरम् तत्को नाम गुणो भवेत् स गुणिनां यो दुर्जनैर्नाङ्कितः। अस्य पदच्छेदं कुर्मः। सर्वप्रथमं जाड्यं ह्रीमति गण्यते व्रतरुचौ दम्भः शुचौ कैतवम्। अस्यां पंक्तौ तु स्पष्टं दृश्यते। शूरे निर्घृणता मुनौ विमतिता दैन्यं प्रिया लापिनी। अत्रापि स्पष्टता अस्ति। तेजस्विनी अवलिप्तता, अत्र इको यणचि द्वारा यण संधि अस्ति। तेजस्विनी रस्वीकार है, अवलिप्तता। मुखरता वक्तरी अशक्ति, अत्रापि को यणचि द्वारा इकारस्य यकार अस्ति। वक्तरी अशक्तिः स्थिरम्। तत्कः नाम उत्तु संधि अस्ति। अत्र चर्त्वमस्ति। तद् धन कः तत्कः। कः नाम को नाम उत्तमस्ति। गुणः भवेत् उत्तमस्ति। भवेत् सः अत्र चर्त्वमस्ति। गुणिनां यः दुर्जनैः न अंकितः ऋत्वं न दीर्घः इति अत्र पदच्छेदः अस्ति। प्रस्तुते श्लोके कविना वर्णितं यत् दुर्जनः सुजनानां सुगुणान् दूषयति। एतस्मिन् संसारे एतादृशाः बहवः दुर्जनाः सन्ति ये सर्वदा सज्जनानां सद्गुणान् दूषयन्ति, सद्गुणेषु अपि दोषान् एव पश्यन्ति। तदेव अत्र भर्तृहरिणा कविना बहु सम्यक्तया अस्माकं कृते श्लोकः निर्मितः अस्ति। ते पाठयन्ति। अस्य अन्वयं पश्यामः। ह्रीमति जाड्यं गण्यते, एतत् क्रियापदम् अग्रे सर्वैः सह युक्तं भविष्यति। तो ह्रीमति जाड्यम् एकम्, व्रतरुचौ दम्भः, शुचौ कैतवम्, शूरे निर्घृणता मुनौ विमतिता, प्रियालापिनी दैन्यम्, तेजस्विनी अवलिप्तता, वक्तरी मुखरता, स्थिरे, अत्र स्थिरे अस्ति। स्थिरे अशक्तिः, ये अशुद्धम् अस्ति, स्थिरं नास्ति, स्थिरे अस्ति। गण्यते, एतत् क्रियापदम् अत्र युज्यते। गण्यते तत् गुणिनां कः गुणः भवेत्, को नाम गुणो भवेत्। तत् गुणिनां सः को नाम गुणो भवेत् यह दुर्जनैः नाङ्कितः।
इति अत्र अन्वयः अस्ति। व्याख्यां पश्यामः। रीमति, रीमत् शब्दस्य सप्तमी एकवचनमस्ति। री अस्ति यस्य सः रीमान्। री नाम लज्जा। लज्जामति, लज्जाशीले जने यदि कश्चन सज्जनः लज्जाशीलः अस्ति तर्हि तस्मिन् जाड्यं जडस्य भावः मान्द्यमस्ति। दुर्जनाः वदन्ति तस्मिन् गुणे कि एषः तु जडे अस्ति। रीमति जाड्यं। व्रतरुचौ, यदि सज्जनस्य साधुजनस्य व्रतस्य अथवा व्रतेषु रुचि अस्ति तर्हि व्रतरुचौ व्रतशुद्धौ दम्भः आडम्बरः। एषः तु आडम्बरम् आचरति, आडम्बरं करोति, एवं दुर्जनाः दूषयन्ति। शुचौ, पवित्रतायां पवित्रजने तेषां कथनं भवति कैतवम्। कितवस्य भावः कपटता। कितवः नाम कैतवं नाम कपटताम् आचरति। एषः कपटम् आचरति, कपटी अस्ति। यदि शुद्धि पवित्रजनः अस्ति तर्हि तस्मिन् विषये वदन्ति एषः तु कपटी अस्ति। कश्चन शूरः अस्ति, यदि शूरता गुणः अस्ति सज्जने तर्हि वीरपुरुषे शूरवीरे निर्घृणता अर्थात निर्दयता। निर्घृणता अत्र शुद्धि अस्ति, उपरि निर्घृणता अस्ति, शुद्धम् एतत् नीचे अस्ति। मुनौ मननशील जने, यह मननशील अस्ति तस्य कृते वदन्ति विमतिता। अर्थात एतस्य तु मति एव नष्टा, मति एव गता, बुद्धिहीनता अस्ति अस्य। सः मननं करोति, बहु न वदति, तर्हि बुद्धिहीनः अस्ति इति तेषां चिन्तनं भवति, कथनं भवति। प्रियालापिनी, यदि कश्चन सज्जनः प्रियालापं करोति, प्रियम् आलपति, मधुरं भाषति जने, मधुरभाषिणी जने। दैन्यं, ते वदन्ति दुर्जनाः कि दीनस्य भावम् आचरति, एतत् दीनः अस्ति। मधुरभाषिणी जने दीनम् आचरति, दैन्यभावम् आचरति इति दुष्टाः वदन्ति। यदि कश्चन साधुजनः तेजस्वी अस्ति तो तेजस्विनी ओजस्वी पुरुषे तेषां चिन्तनं भवति कि एषः तु अवलिप्तः अस्ति, अर्थात् अभिमानी अस्ति। तेजस्वी अस्ति तर्हि तेषां कृते तेषां कथनं भवति, एषः तु अभिमानी अस्ति। यदि साधुजनः वक्ता अस्ति, उत्तम भाषणकर्ता अस्ति, तस्य कृते ते दूषयन्ति कि मुखरता अस्ति एषः। अस्मिन् तु मुखर, ऐसे तो बहु मुखर अस्ति, अर्थात दुर्मुखता अस्ति, बहु वदति। तर्हि वस्तुतः वक्ता इति एकः गुणः, किन्तु वक्तरि गुणे भाषणशीले जने तेषां दुर्जनानां दूषणं भवति कि एषः तु मुखरः अस्ति, बहु वदति। यदि कदाचित् साधुजनः स्थिरः भवति, निश्चलचित्तयुक्तः भवति, तर्हि तस्मिन् निश्चलचित्तयुक्ते जने तेषां दूषणं भवति अशक्तिः, अर्थात असामर्थ्यम्। इति सामर्थ्यमेव नास्ति। तो एते ये गुणाः सन्ति, तेषु सर्वेषु गुणेषु दूषणमेव पश्यन्ति दुर्जनाः इति अत्र श्लोके वर्णितमस्ति, गण्यते। तस्मात् कारणात् गुणिनां गुणयुक्तजनानां सः कः विशिष्टः नामकः गुणः भवेत्, गुणः स्यात्, यह दुर्जनैः यह खलजनैः न अंकितः न चिह्नितः। एतस्य कथनस्य तात्पर्यमस्ति सद्गुणयुक्त जनानां ये केऽपि सद्गुणाः सन्ति तेषु सर्वेषु सद्गुणेषु दुर्जनजनाः दुर्गुणान् एव पश्यन्ति। एतस्य भावार्थः अस्ति दुर्जनैः लज्जा संपन्न जने मूर्खता। यदि लज्जा संपन्नता अस्ति तो वदन्ति ते मूर्ख अस्ति। व्रतादिषु रुचिशीले जने पाखंडिता। पवित्र चरित्र जने कपटता, कि पवित्र जने अस्ति कश्चित् कपटी अस्ति। पराक्रमी जने निर्दयता, यदि पराक्रमं प्रदर्शयति तर्हि निर्दयी अस्ति। मननशील जने करे बुद्धिहीन अस्ति, यतः न वदति। मधुर भाषण युक्ते जने दीनतां ते दूषयन्ति।
तपस्वी पुरुषे दर्प भावनाम ते वदन्ति, ये दर्पी अस्ति ये सब। भाषण शक्ति संपन्ने जने वदन्ति, ये वाचालय अस्ति, वाचालता। निश्चल बुद्धि युक्त जने अशक्ति इति संभाव्यते। गुणिजनानां कोऽपि एतादृशः गुणः नास्ति यो दुष्टजनानां निंदा विषये न भवेत्। अर्थात गुणिनाम् एकः अपि गुणः दुर्जने अदूषितः नास्ति। सर्वेषु सद्गुणेषु ते दूषणं कुर्वन्ति एव। अतः प्रिय छात्राः, अस्माभिः एतत् ध्यातव्यं यत् सज्जनता न त्याज्या। दुर्जनानां यः स्वभावः अस्ति तेषां स्वभावः भवतु नाम, दूषणं कर्तुं तेषां स्वभावः भवति। सज्जनानां सद्गुण प्रदर्शनं स्वभावः अस्ति, ते सर्वदा सद्गुणान् एव प्रदर्शयन्तु, ते अन्येषां कारणात् कदापि विचलिताः न भवन्तु इति श्लोकस्य भावः अस्ति। श्लोकेन एषा एव शिक्षा अस्माकं कृते महाकविना प्रदत्ता अस्ति। व्याकरणस्य चर्चा रीमति त्यमतु प्रत्यय अस्ति, सप्तमी एकवचनं। जाड्यं जडस्य भावः इति स्यः प्रत्यय अस्ति। जाड्यं जडशब्दात् व्रतस्य रुचौ अथवा व्रते रुचि, यस्य सः व्रत रुचि बहुव्रीहि अस्ति। तो दम्भः दम्भ घयन्तं पदमिदं, कितवस्य भावः कैतवम् अनन्तं पदम्। निर्घृणिता निर्घृण शब्दात् तल विस्तृत्य उक्षयं टाप करणेन निर्घृणता। एवमेव विमति शब्दात् भावे तल करणेन टाप करणेन विमतिता। दीनस्य भावः दैन्यं स्यः प्रत्यय दीन शब्दात्। अवलिप्तता अवुपसर्गः लिप् धातुक तय प्रत्यय अवलिप्त स्थित विवक्षयं टाप करणेन अवलिप्तता। तथैव मुखर शब्दात् तल स्थित विवक्षयं तल टाप आदि करणेन मुखरता। अशक्ति न शक्ति न समासः अंकितः अंक तय इति अत्र मुख्यतया व्याकरणमस्ति। कोशस्य चर्चा यदि क्रियते बालकाः तर्हि अत्र कोशः जडः अज्यः मंदः इत्यादयः सन्ति। कलंकांकौ लांछनं च, कलंक अंक कलंक अंक लांछनम इति पर्यायाः सन्ति। कपट शब्द अस्त्री, कपटः कपटम् इत्युक्ते उभयलिङ्गे अस्ति, स्त्रीलिङ्गे नास्ति। व्याज दम्भोपधय छद्म कैतव एति सर्वे पर्यायाः सन्ति। एतस्मिन् श्लोके शार्दूल विक्रीडितं छन्दः अस्ति, यथा पूर्वमपि अस्माभिः गीतं। तस्य लक्षणमस्ति सूर्याश्वैर्यदिमः सजौ सततगा शार्दूलविक्रीडितम् इति नवम्यां भवद्भिः पठितमस्ति। तदेव समुच्चय अलङ्कारः अस्ति यत् सद्गुणानां पुनः दूषणानाम् अत्र समुच्चयः अस्ति। अस्तु, वयम् अग्रे चलामः। लोभश्चेदगुणेन किं पिशुनता यद्यस्ति किं पातकैः। सत्यं चेत्तपसा च किं शुचिमनो यद्यस्ति तीर्थेन किम्। सौजन्यं यदि किं गुणैः सुमहिमा यद्यस्ति किं मण्डनैः। सद्विद्या यदि किं धनैरपयशो यद्यस्ति किं मृत्युना। एक बार हम पुनः गायामः। लोभश्चेदगुणेन किं पिशुनता यद्यस्ति किं पातकैः। सत्यं चेत्तपसा च किं शुचिमनो यद्यस्ति तीर्थेन किम्। सौजन्यं यदि किं गुणैः सुमहिमा यद्यस्ति किं पण्डनैः। सद्विद्या यदि किं धनैरपयशो यद्यस्ति किं मृत्युना। लोभश्चेत् सत्वश्चतु संधि अस्ति अत्र बालकाः। चेत् अगुणेन अत्र जस्त्वं। किं पिशुनता यदि अस्ति तलन्तं पदमस्ति, पिशुन शब्दात् तल प्रत्ययान्तं पदम्। यदि अस्ति यद्यस्ति यणसन्धिः अस्ति अत्र। किं पातकैः। सत्यं चेत् तपसा, चेत् तपसा इत्यत्र चर्त्वमस्ति। किं शुचिमनः, शुचिमनः यस्य सः, शुचिमनः यदि अस्ति स तु पुरुषः शुचिमनः भवति।
शुचि चेतद मनः शुचि मनः। यदि अस्ति यद्यस्ति तीर्थेन किम सौजन्यम सुजनस्य भाव सौजन्यम सेयंतम पदमस्ति। अत्र सुजन शब्दात् यदि किम गुणैः सुमहिमा इमिनिच प्रत्यांतम पदमस्ति पुल्लिंगे। यदि अस्ति यद्यस्ति यणसंधि किम मंडनैः सद्विद्या सति चासो विद्या सद्विद्या कर्मधारय अस्ति। यत्र यदि किं धनैः अपयश ऋतुसंधि अपयशः यदि उत्वमस्ति यदि अस्ति अत्रापि यणस्ति किं मृत्युना। प्रस्तुते श्लोके तस्य प्रसंगं पश्यामः। प्रस्तुते श्लोके कविना उपदिष्टं यत् अस्माभिः किं ग्राह्यं किं अग्राह्यं। संसारे सर्वविध तत्वानि सन्ति किंतु सर्वाणि तत्वानि ग्राह्याणि न भवन्ति। मानवेन कानि कानि तत्वानि ग्राह्याणि सन्ति कानि अग्राह्याणि अर्थात् त्याज्यानि सन्ति तेषाम् अत्र दिग्दर्शनं महाकविना अत्र कृतमस्ति। पदच्छेदः अस्माभिः कृतः एव। अन्वयं पश्यामः। अन्वयः अपि सरलः अस्ति। लोभश्चेत् अगुणेन किम् चेत् लोभः अगुणेन किम्। यदि पिशुनता अस्ति पातकैः किम् द्वितीयम्। सत्यं चेत् तपसा च किम्। यदि शुचि मनः अस्ति तीर्थेन किं प्रयोजनम्। यदि सौजन्यं गुणैः किम्। यदि सुमहिमा अस्ति मंडनैः किम्। यदि सद्विद्या अस्ति धनैः किम्। यदि अपयशः अस्ति मृत्युना किम्। इति अत्र सरलः एव अस्ति। वयं व्याख्यां कुर्मः। अत्र कवि व्याख्यानं ददाति। लोभः भवति लुब्धता धनस्य तृष्णा लोभः उच्यते। तो धनस्य तृष्णा यदि अस्ति लोभभावः अस्ति चेत् तर्हि अगुणेन दुर्गुणेन किं प्रयोजनम्। अर्थात् लोभः एव एक प्रकारकं दुर्गुणमस्ति। यदि लोभ धनस्य तृष्णा अस्ति जीवने तर्हि अन्य दुर्गुणेन बहु प्रयोजनं नास्ति। द्वितीयं यदि पिशुनता अस्ति कर्णे जपता। इसे दोषे अस्ति हिंदी भाषायां चुगलखोरी इत्यादिकं वदन्ति। परदोष सूचकता सर्वदा परेषां दोषानेव सूचयन्ति केचन जनाः। कर्णे जपा भवन्ति पिशुना भवन्ति। यदि पिशुनता नामकः दोषः अस्ति विद्यते वर्तते तर्हि पातकैः पापकर्मभिः किल्बिषैः दुष्कर्मभिः किं प्रयोजनम्। अर्थात् प्रयोजनं नास्ति। किमपि प्रयोजनं नास्ति। यतोहि एतत् एव महत् पातकम् अस्ति कर्णे जपता। तृतीयं सत्यं चेत् यदि जीवने सत्यमस्ति ऋतमस्ति चेत् तर्हि तपश्चर्यया शब्दस्य तृतीया अस्ति तपसा तृतीयान्तं। तो तपश्चर्यया च किं प्रयोजनम्। यदि अर्थात् यदि सत्यभाषणं जीवने अस्ति तर्हि तपस्या द्वारा बहु अधिकं फलं नास्ति। सत्यभाषणम् एव एक प्रकारकं तपः अस्ति इति। अतः सत्यं ग्राह्यं। धनतृष्णा त्याज्या पिशुनता त्याज्या सत्यं ग्राह्यम्। शुचि मनः यदि पवित्रं मनः अस्ति विद्यते यदि मानसिक पवित्रता अस्ति तर्हि तीर्थेन भिन्न भिन्न तीर्थानि सन्ति संसारे। तत्र तीर्थ जगन्नाथपुरी इत्यादि गमनेन कुत्रापि आदि कथनेन सर्वेषां ग्रहणं भवति। किं प्रयोजनम्। अर्थात् प्रयोजनमेव नास्ति। मानसिक शुद्धि नास्ति आचारहीनं न पुनन्ति वेदाः। अर्थात् सदाचारहीनं जनं वेदाः अपि न पावयन्ति पवित्रं कुर्वन्ति इति समर्थकम् अस्ति यस्य। यस्य मनसि पवित्रता नास्ति सः सर्वेषु तीर्थेषु अटेत नाम तदापि तस्य कल्याणं न भविष्यति। अतः तीर्थेन किम्।
तो आवश्यकं किं ग्राह्यं पवित्रं मनः भवेत् इति अस्माकं ग्रहणयोग्यम् अस्ति अस्माभिः। यदि सौजन्यं सुजनता सज्जनता यदि अस्ति तर्हि गुणैः दया दाक्षिण्य परोपकारादिभिः किं प्रयोजनम्, अर्थात प्रयोजनं नास्ति। सुजनता सज्जनता एव एकं महत्वपूर्णं ग्रहणीयः गुणः अस्ति, ग्राह्यः गुणः अस्ति। यदि सुमहिमा यदि शोभनं गौरवम् अस्ति, सर्वत्र उत्तम महिमा अस्ति, सुयशः अस्ति विद्यते, तर्हि मण्डनैः आभूषणैः अलङ्करणैः किं प्रयोजनं, नास्ति प्रयोजनं। यदि सत् अनवद्यम् अस्ति, सत्तत्वम् अस्ति, तर्हि विद्या वेदादि शास्त्रज्ञानम् अस्ति, तद्विद्या अस्ति उत्तमा। यदि विद्या वेदादि शास्त्राणां ज्ञानं यदि अस्ति तर्हि धनैः वित्तैः किं प्रयोजनं, विद्याधनं सर्वधन प्रदानम् इति उक्तमेव। अतः यदि सद्विद्या अस्ति, सद्विद्या कथिता अस्ति वेदादि शास्त्राणां ज्ञानं, तर्हि धनैः विविधैः धनैः किं प्रयोजनम्, अर्थात बहु प्रयोजनं नास्ति। यदि अपयशः अस्ति, यदि जीवने अपकीर्ति अस्ति, तर्हि मृत्युना किम्। भगवद्गीतायामपि भगवता श्रीकृष्णेन कथितं संभावितस्य च अकीर्तिर्मरणादतिरिच्यते, अर्थात सम्माननीय जनस्य कृते यदि तस्य अपकीर्तिः भवति तर्हि मृत्युना बहु प्रयोजनं नास्ति। मृत्योः अपेक्षया मरणम् अपकीर्तिः अधिकं वरम्, अर्थात संभावितस्य च अकीर्तिः मरणात् अतिरिच्यते, मृत्योः अपेक्षयापि अधिका अस्ति। अस्तु, तो अत्र लोभः त्याज्यः, पिशुनता त्याज्या, सत्यं ग्राह्यं, शुचि मनः ग्राह्यं, सौजन्यं ग्राह्यं, सुमहिमा ग्राह्यः, सद्विद्या ग्राह्या, अपयशः त्याज्यः। तो अत्र लिखितमस्ति किं ग्राह्यं किम् अग्राह्यम्। तो एतद्वयम् अत्र पठितवन्तः। अत्र भावार्थे अस्ति यदि मनुष्यस्य मनसि लोभः विद्यते तर्हि दुर्गुणानां कापि आवश्यकता नास्ति। दुर्गुणः एव प्रधानः अवगुणः वर्तते। यदि दुर्जनता अस्ति अन्य पाप कर्म भी कः लाभः, किं प्रयोजनम्। यदि सदा सत्य भाषणं क्रियते तर्हि तपसा किं प्रयोजनम् अस्ति। यदि मनः पवित्रं तर्हि तीर्थाटनस्य का आवश्यकता। चेतसि सज्जनत्वं यदि विद्यते ते चेत् दया दाक्षिण्यादिभिः सुगुणैः किं प्रयोजनम्। यदि सन्महिमा अस्ति तर्हि अलङ्करणैः न किमपि प्रयोजनम्। यदि वेदादि सत्शास्त्र ज्ञानं वर्तते तर्हि धनै न प्रयोजनम्। यदि अपकीर्तिः अस्ति तर्हि मरणेन का आवश्यकता। अत्र कविना उपदिष्टं यत् लोभ पिशुनता अपयशादि दुर्गुणान् परित्यज्य मानवैः सत्यता सज्जनता पवित्रता सुमहत्तादि सुगुणाः समादरणीयाः इति। अर्थात दुर्गुणानां त्यागः कर्तव्यः, सद्गुणानां ग्रहणं कर्तव्यम्। अत्र व्याकरणं लुभ धातु घ प्रत्यय द्वारा लोभः भवति। पिशुन शब्दात् तलन्तं पदमस्ति, तल प्रत्ययेन पिशुनता भवति। पातक पत धातु णिच प्रत्यय णवुल कर्णेन पातकः तैः पातकैः। सौजन्य सुजनस्य भावः इत्यर्थे सुजन शब्दात् से प्रत्यय भवति। मंड धातु लुट् प्रत्यय तृतीया बहुवचनान्तं पदं मंडनैः। कोशः यदि अत्र दृश्यते अस्माभिः तो प्रिय छात्राः अत्र पिशुनः दुर्जनः खलः एते त्रयः पर्यायाः सन्ति पिशुनस्य। सत्यस्य पर्यायमस्ति सत्यं तथ्यम् अमृतं सम्यक् एते सर्वे सत्यस्य पर्यायाः। मृत्यु इत्यस्य पर्यायः अस्ति मरणम् इत्यमरः शार्दूल विक्रीडितं छन्दः। अत्र अर्थापत्तिः अस्ति यतो हि सर्वत्र एतदागतमस्ति एतेन किं प्रयोजनम् अर्थात न किमपि प्रयोजनं। तो अर्थस्य आपत्तिः अस्ति। लोभश्चेत् अगुणेन किम्। यदि लोभः अस्ति तर्हि अगुणेन दुर्गुणेन किं प्रयोजनम् अर्थात अत्र अर्थस्य आपत्तिः आगच्छति।
अर्थात नास्ति किमपि प्रयोजनम्। अतः अत्र सर्वत्रापि एतादृशी एव स्थितिः अस्ति, तो अर्थापत्ति अलङ्कारे अत्र दृश्यते। अस्तु, अग्रिमं श्लोकं वयं पठामः। नैकश्चित् चण्डिकोपानामात्मीयो नाम भूभुजाम् होतारम् अपि जुह्वानं स्पृष्टो दहति पावकः। नैकश्चित् चण्डिकोपानामात्मीयो नाम भूभुजाम् होतारम् अपि जुह्वानं स्पृष्टो दहति पावकः। श्लोके षष्ठं गुरुर्जेयं सर्वत्र लघुपञ्चमम् द्विचतुष्पादयोर्ह्रस्वं सप्तमं दीर्घमन्ययोः। अत्र अनुष्टुप् नामकं छन्दः। अनुष्टुप् छन्द श्लोकनाम्नापि प्रसिद्धः अस्ति। यथा वयं गातुम् इच्छामः, अस्माकं कण्ठस्य सामर्थ्यं, तथैव वयम् एतस्य श्लोकस्य छन्दसः गानं कर्तुं शक्नुमः। अस्तु, एतस्य पदच्छेदं पश्यामः। कस्यचित् सत्वश्चतु सन्धिः अस्ति अत्र। कश्चित् कश्चित् चित् चण्ड, अत्र श्चुत्वम् अस्ति। चण्डकोपानां, चण्डः कोपः यस्य स चण्डकोपा, तेषां चण्डकोपानाम् आत्मीयः नाम उत्तुसन्धिः अस्ति। भुवं भुङ्क्ते तच्छील भूभुक्, तेषां भूभुजाम् उत्पत्समासः अस्ति अत्र। होतारं त्रिजन्तं पदम् अस्ति, द्वितीया एकवचनान्तं। होता होतारौ होतारः होतारम् अपि। जुह्वानं शानजन्तम् अस्ति अत्र पदम्। जुह्वानं हू धातु अस्ति शानच् प्रत्यये। स्पृष्टः द्वितीयान्तं पदम्। स्पृष्टः दहति उत्वसन्धि अस्ति। ते प्रत्ययं स्पृश धातु ते प्रत्यय स्पृष्टः उत्वसन्धि स्पृष्टः दहति हसिचे द्वारा भवति पावकः नगुल् प्रत्यान्तम् एतत् पदम्। अत्र प्रसंगे अस्ति अत्यंत कोपनशीलानां नृपाणाम् अनुग्रहस्य आशा दुराशा एव भवति इति अत्र कवि सोदाहरणं वर्णयति। सोदाहरणं वर्णयति इत्युक्ते दृष्टान्तलङ्कारः अस्ति। अत्र अग्नेः, यः अग्नेः अत्र हवनकर्तारमपि अग्नि ज्वालयति इति तस्य दृष्टान्तमस्ति। अत्र अन्वयं पश्यामः। चण्डकोपानां भूभुजाम् आत्मीयो नाम कश्चित् न, अर्थात कश्चित् अपि आत्मीयं नाम न, आत्मीय न आत्मीय नाम। पावकः जुह्वानं होतारमपि स्पृष्टः दहति एव सत्यम्। अर्थात चण्डकोपानां येषां कोपः चण्डः उग्रः भवति, उग्र क्रोधयुक्तानां भूभुजां भुवं भुङ्क्ते या भुञ्जन्ति ये तेषां नृपाणां, येषां अर्थात भूभुज शब्दः अस्ति नृपस्य पर्यायः। भूभुक् भूभुजौ भूभुजः षष्ठी बहुवचने अस्ति भूभुजां। कीदृशानां चण्डकोपयुक्तानां अर्थात उग्र क्रोधशीलानां नृपाणां कश्चन जने अपि आत्मीय न स्वजने न भवति। हिंदी भाषायां जना वदन्ति न, यत् राजा के आगे आगे नहीं जने। तस्य कथनस्य एतदेव तात्पर्यमस्ति। यतो न जाने कदा क्रोधः आगच्छेत् कदा तस्य प्रहारः भवेत्। अतः तत्र सावधानता परमावश्यकी अस्ति। मानवजीवनेन संसारे कथं व्यवहरणीयम् एतदेव तु नीतिशतकारेण वर्णितमस्ति। अतः भर्तृहरि वदति कि प्रचण्डकोपयुक्तानां नृपाणां कश्चनपि जनः आत्मीयः स्वजनः न भवति। अत्र दृष्टान्ते अस्ति पावकस्य, अर्थात पावकानाम् अग्निः अनलः स्पृष्टः यदि करस्पर्शः प्राप्तः, केनापि स्पर्शं प्राप्तः चेत् तर्हि जुह्वानं हवनकर्तारं, यः हवनं करोति होता अथवा यजमानः कोऽपि, तं यजमानं होतारं वा ऋत्विजमपि दहति ज्वालयति एव तापयति एव। अग्नि एवं न दयां करोति यत् एषः तु मयि जुहोति, दयां न प्रकटयति अपितु
स्पृष्टं जनं दहति एव। इत्युक्ते क्रोधशीलानां जनानां कोऽपि स्वजनः न भवति इति अत्र अस्ति। उग्रक्रोधवतां भूपतीनां कोऽपि जनः स्वजनः न भवति, यतो हि कुपिता नृपा सर्वान् जनान् समानरूपेण दण्डयन्ति। अत्र कवि दृष्टान्तं प्रस्तौति यत् अग्नौ कदाचित् करस्पर्शः भवति, हस्तस्य स्पर्शः भवति चेत् तर्हि असौ अनलः सह अग्नि हवनं कुर्वन्तं पुरोहितं ऋत्विजम् अपि दहति ज्वालयति। अत्र व्याकरणम् अस्माभिः पूर्वं कृतमेव। भूभुज शब्दे उपपदसमासे अस्ति, कृबन्तम् एतत् पदं षष्ट्यन्तम्। आत्मीय आत्मन शब्दात् च छकारस्य आयने लिए फुटकजलाम द्वारा ईय आदेश भूत्वा आत्मीय है। पावक पूय पवने धातु नवुल प्रत्यय नवुल उकारस्य अकादेश भूत्वा पावक है। ऊद धातु त्रिश प्रत्यय होता होतारो होतारे द्वितीयायां एकवचनमस्ति कर्तरीयम्। जुह्वानम् अत्र हु धातु शानच् प्रत्यय स्पृश धातु ते प्रत्यय स्पृष्ट इति भवति। कुप धातु घय प्रत्यय कोपः तेषां कोपानम्। अत्र कोशस्य यदि चर्चा क्रियते चेत् चण्डस्त्वत्यन्त कोपनः। चण्ड इत्यस्य पर्यायः अस्ति अत्यन्त कोपनः इति अमरः। कृशानु अग्नि इत्यस्य अस्ति कृशानु पावको नलः। अत्र अनुष्टुप् छन्दः अस्ति, पूर्वं चर्चितमेव। दृष्टान्त अलङ्कारः अस्ति। अग्नेः दृष्टान्तमाध्यमेन संसारस्य जनेभ्यः कवि शिक्षयति यत् कदापि क्रोधयुक्तानां जनानां समीपे न स्थातव्यं। तेषां कोऽपि आत्मीयः न भवति। ते कस्यापि उपरि कदापि क्रोधं प्रदर्शयितुं शक्नुवन्ति। अस्तु प्रिय छात्राः, वयम् अग्रिमश्लोकेन सह पुनः उपस्थिता भवामः। तावत् भवद्भ्यः सर्वेभ्यः नमो नमः।